आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। तस्माद् है ना अन्ते अस्ति ना तस्माद् अन्नमयादिषु इव आनन्दमयेपि विकारार्थ एव मयड् विज्ञेयो न प्राचुर्यार्थः है ना। इदानीमत्र सूत्राणां योजना क्रियते। सूत्राणि तु एवं व्याख्येयानि कथं तर्हि एतस्य अधिकरणस्य विषयवाक्यं भवति ब्रह्म पुच्छं प्रतिष्ठा है ना। तर्हि इदं वाक्यं किम् इत्यत्र किम् आनन्दमय अवयवत्वेन ब्रह्म विवक्ष्यते उत स्वप्रधानत्वेन इति एषः अत्र विचारः वर्तते, संशयः वर्तते। किमत्र ब्रह्म विवक्ष्यते वक्तुम् इष्यते कथम् आनन्दमय अवयवत्वेन, आनन्दमयस्य अवयवत्वेन ब्रह्मणः अत्र विवक्षा वर्तते अथवा स्वप्रधानत्वेन इति। पूर्वपक्षी वदति पुच्छ शब्दात् अवयवत्वेन है ना। ब्रह्म पुच्छं प्रतिष्ठा, पुच्छ शब्दः अवयववाचकः वर्तते, अतः पुच्छ शब्दात् अत्र अवयवत्वेन ब्रह्मणः विवक्षा वर्तते इति पूर्वपक्षे प्राप्ते उच्यते आनन्दमयो अभ्यासात् इति सूत्रम् है ना। कि आनन्दमयः आत्मा इत्यत्र ब्रह्म पुच्छं प्रतिष्ठा इति स्वप्रधानमेव ब्रह्म उपदिश्यते है ना। कुतः अभ्यासात् है ना। अभ्यासात् इत्युक्ते केवलस्य स्वप्रधानस्य ब्रह्मणः एव अभ्यासः शास्त्रे दृश्यते। कथं तदुच्यते असन्नेव स भवति इत्यस्मिन् निगमनश्लोके ब्रह्मानन्दवल्ल्याः यः निगमनश्लोकः वर्तते, उपसंहारात्मकः श्लोकः वर्तते, तत्र तस्मिन् निगमनश्लोके ब्रह्मणः एव केवलस्य अभ्यस्यमानत्वात् है ना। ब्रह्मणः एव तत्र अभ्यासः वर्तते। अतः ब्रह्म स्वप्रधानतया एव ब्रह्मत्र विवक्ष्यते न तु आनन्दमयस्य अवयवत्वेन। अनन्तरं द्वितीयं सूत्रं विकारशब्दान्नेति चेन्न प्राचुर्यात् इति द्वितीयं सूत्रमस्ति। तत्र विकारशब्देन अवयवशब्दः अभिप्रेतः है ना। तत्र विकारशब्दः अवयवस्य वाचकः वर्तते इत्यन। अतः तेन विकारशब्देन अवयवशब्दः अभिप्रेतः। कुतः पुच्छम् इति अवयवशब्दात् है ना। इदानीं पूर्वपक्षी अत्र वदति कि अत्र स्वप्रधानस्य ब्रह्मणः निरूपणं वक्तुं न शक्यते, यतोहि अत्र ब्रह्म पुच्छं प्रतिष्ठा इत्यत्र पुच्छशब्दः वर्तते। अतः पुच्छशब्दप्रयोगात् अवयवभूतस्य ब्रह्मणः निरूपणम् अत्र अस्ति, न तु स्वप्रधानस्य ब्रह्मणः निरूपणं। तदत्र उच्यते पुच्छम् इति अवयवशब्दात् न स्वप्रधानत्वं ब्रह्मणः है ना इति यदुक्तं, पूर्वपक्षिणा यदुक्तं तस्य परिहारो वक्तव्यः। सिद्धान्तिना तस्य परिहारः वक्तव्यः। स परिहारः अत्र उच्यते नायं दोषः प्राचुर्यादपि अवयवशब्दोपपत्तेः है ना। तस्य कः अर्थः है ना कि प्राचुर्यादपि है ना, प्राचुर्यादपि अवयवशब्दः प्राचुर्यादपि अवयवशब्दोपपत्तेः इत्युक्ते प्राचुर्यं नाम प्रायापत्तिः, अवयवप्राये वचनम् इत्यर्थः। तस्य किञ्चित् एतत् व्याख्यानं क्रियते, तदेकवारं पश्यामः कि अन्नमयादीनां हि शिर आदिषु पुच्छान्तेषु अवयवेषु उक्तेषु अवयवेषु आनन्दमयस्यापि शिर आदीनि अवयवान्तराणि उक्त्वा अवयवप्रायापत्या ब्रह्म पुच्छं प्रतिष्ठा इत्याह न अवयवविवक्षया। अत्र किम् उच्यते वस्तुतः अत्र एवमस्ति है ना। विकार इति शब्दस्य अर्थः अत्र अवयवः इति क्रियते है ना। अतः विकार शब्दात् है ना। तर्हि विकार शब्दस्य अर्थः भवति अवयव इत्युक्ते विक्रियते अनेन इति विकारः इत्युक्ते अवयवः है ना। अनन्तरम् अवयवप्रायापत्तिः इत्युक्ते अवयवक्रमस्य बुद्धौ प्राप्तिः, तद् अवयवप्रायापत्तिः इति उच्यते।
एतस्य कः अर्थः? एतस्य एवम् अर्थः कि अत्र नाम एतस्यां ब्रह्मानन्दवल्ल्यां यत् सत्यं ज्ञानम् अनन्तं ब्रह्म प्रकृतं वर्तते, तस्य ब्रह्मणः ज्ञानार्थं पञ्चकोशाः कल्पिताः सन्ति। अनन्तरम् इमे पञ्चकोशाः पक्षित्वेन कल्पिताः सन्ति। पक्षित्वेन कल्पिताः इत्युक्ते कश्चन पक्षी एकस्मात् स्थानात् डयनं कृत्वा गन्तव्यं प्राप्नोति, है ना? तर्हि सः पक्षी स्वस्थानात् गन्तव्यं कथं प्राप्नोति? तर्हि तस्य अवयवाः तत्र भवन्ति, है ना? यदा सः एवं डयनं करोति, गमनं करोति, तदानीं सर्वा अग्रे शिरः भवति, अनन्तरं पक्षद्वयं भवति, अनन्तरं मध्यभागः भवति, अनन्तरं पुच्छं भवति, है ना? इमे नाम पञ्च अवयवाः भवन्ति तस्य। अतः एभिः पञ्चभिः अवयवैः सः एकस्वस्थानात् गन्तव्यं प्राप्नोति। तद्वदेव अयं यः जीवः वर्तते, तस्य जीवस्य कृतेपि गन्तव्यं ब्रह्म वर्तते। तर्हि जीवस्यापि कल्पना, नाम जीवात्मनः अपि कल्पना अत्र पक्षिरूपेण कृता वर्तते। अतः इदानीमत्र नाम एतादृशस्य ब्रह्मणः ज्ञानार्थम् अत्र ये पञ्चकोशाः कल्पिताः सन्ति, तत्र श्रुतेः तात्पर्यं नास्ति। इत्युक्ते यथार्थतया एषः आत्मा भवति, एतस्य आत्मनः इमे पञ्चकोशाः भवन्ति, अनन्तरम् उपरि उपरि यथा डाक्टर् एवं सर्जरी करोति तदा न चर्मणः एवं भेदनं कृत्वा एकैकं लेयर् यद् भवति, तथा किमपि एवं क्रियते तदानीं न सिद्ध्यति। अतः केवलम् अस्माकं बुद्धौ तादृशं यद् ब्रह्म वर्तते तस्य ब्रह्मणः ज्ञानं भवेत्, अनन्तरं बुद्धिः अस्माकं सविषयस्य ग्रहणमेव कर्तुं शक्नोति, तथा बुद्धेः अभ्यासः वर्तते। निर्विषयकं ज्ञानं बुद्धेः तथा अभ्यासः नास्ति, है ना? निर्विषये ज्ञाने बुद्धेः प्रवृत्तिरेव न भवति। एवं रूपेण तस्य ब्रह्मणः ज्ञानार्थम् इमे पञ्चकोशाः कल्पिताः सन्ति। अतः कोशानां निरूपणे श्रुतेः तात्पर्यं नास्ति, ब्रह्मणः ज्ञानं तत्रैव श्रुतेः तात्पर्यमस्ति। इदानीं किमस्ति, यदा एवं रूपेण एतेषां कोशानां पक्षित्वेन कल्पना कृता वर्तते, तर्हि पक्षिणः तु अवयवाः भवन्ति। तर्हि एते अवयवाः इदानीम् अन्नमयाद् आरभ्य, है ना, अन्नमयस्य यद् स्वरूपं वर्तते, नाम इदानीम् अन्नमय अनन्तरं प्राणमय, तर्हि प्राणमयकोशः वर्तते। तर्हि प्राणमयकोशस्य शरीरं किमस्ति? अन्नमयकोशः। अनन्तरं विज्ञानमय मनोमय वर्तते, तर्हि मनोमयस्य शरीरं किमस्ति? मनोमयस्य शरीरं प्राणमय वर्तते। विज्ञानमयस्य शरीरं किमस्ति? मनोमय। इत्युक्ते पूर्वपूर्वकोशः यः भवति सः उत्तरोत्तरकोशस्य शरीरम् अस्ति, उत्तरोत्तरकोशस्य शरीरम् अस्ति। एवं शरीरम् इत्युक्ते अवयवयुक्तं शरीरं, तदेव शरीरं नाम अवयवसहितं तदेव भवति। इदानीम् अन्तिमः कोशः वर्तते आनन्दमयः। आनन्दमयस्य शरीरं किमस्ति? विज्ञानमय। विज्ञानमयस्य अवयवाः भवन्ति, है ना? किन्तु आनन्दमयेपि विज्ञानमयस्य ये अवयवाः सन्ति ते आनन्दमये उपचर्यन्ते। इत्युक्ते आनन्दमयस्यापि एते अवयवाः सन्ति इति अस्माकं बुद्धौ आयाति, यतोहि अन्नमयस्यापि अवयवाः सन्ति, मनोमय प्राणमय, है ना, विज्ञानमय पर्यन्तं सर्वत्र अवयवाः सन्ति। अनन्तरं पूर्वपूर्वकोशः उत्तरोत्तरकोशस्य शरीरम् अस्ति, तर्हि आनन्दमयस्य शरीरमस्ति विज्ञानमयः। विज्ञानमयस्य अवयवाः सन्ति, तर्हि ते अवयवाः आनन्दमयस्यापि सन्ति इति अस्माकं बुद्धौ अकस्मात् आयाति। अतः आनन्दमयस्य अवयवाः सन्ति इति ज्ञानं भवति। ज्ञानं तद् भ्रान्त्यात्मकमेव अस्ति। अतएव अत्र उच्यते अवयवप्रायापत्तिः, तदुक्तं किल? अवयवप्रायापत्तिः, है ना? इत्युक्ते प्राचुर्यं प्रायापत्तिः, प्रायापत्तिः इत्युक्ते अवयवक्रमः यः अन्नमयाद् आरभ्य विज्ञानमयपर्यन्तं यः अवयवक्रमः अस्ति, तस्य क्रमस्य अस्माकं बुद्धौ प्राप्तिः भवति।
अनन्तरम् उच्यते अन्नमयादीनां हि तदेव अस्ति किल अन्नमयादीनां हि शिर आदिषु पुच्छान्तेषु अवयवेषु उक्त आनन्दमयस्यापि शिर आदीनि अवयवन्तराणि उक्तानि अवयव प्रायापत्या न तत्र ब्रह्मपुच्छं प्रतिष्ठा इति आह न तु अवयव विवक्षया अतः आनन्दमयस्य अवयव विवक्षया तत्र ब्रह्मपुच्छं प्रतिष्ठा इति न उक्तमस्ति यत् कारणम् अभ्यासादिति न स्वप्रधानत्वं ब्रह्मणः समर्थितम्। एकः प्रश्नः अस्ति हा तत्र आनन्दमय अत्र प्राणमय मनोमय विज्ञानमय अत्र आनन्दमयस्य कृते अपि तु दत्तमस्ति किम् तस्य तस्य प्रियमेव शिरः तद् उक्तमस्ति तस्य प्रियमेव शिरं प्रियमेव शिरः तत् सर्वम् उक्तमस्ति तद् कथम् उक्तम् इदम् एवं चिन्तयतु अस्माकं बुद्धिः समानविषयग्राहिका भवति चिन्तयतु तद् अस्माभिः यथा क्रीडा क्रियते किल बालैः यथा क्रीडा क्रियते किल एवं कौवा ओड चिडिया ओड भवति एवमेव चिन्तयतु एवं न इत्युक्ते तर्हि बुद्धेः कश्चित् अभ्यासः भवति बुद्धेः समानविषयग्रहणस्य कश्चित् अभ्यासः भवति अकस्मात् मध्ये यदि गजः इति पदस्य उच्चारणं क्रियते हाथी तदानीम् अस्माकम् अकस्मात् यः प्रवाहः वर्तते तत्र हाथी ओड एवम् उच्यते किल तद्वदेव अत्र अस्ति तद्वदेव अतएव श्रुतिः एवमेव निरूपयति कि अस्माकं बुद्धिः जन्मना आरभ्य सर्वत्र यत्र कुत्रापि शरीरम् अस्ति तत्र सर्वत्र शरीरं नाम अवयवसहितं तदेव बुद्धेः ग्रहणस्य स्वभावः वर्तते बहुकालात् स स्वभावः वर्तते जन्म जन्मान्तरेभ्यः स स्वभावः वर्तते अकस्मात् किमपि एतादृशं किमपि वस्तु आयाति यस्य शरीरं नास्ति अवयवाः न सन्ति तथापि अस्माकं बुद्धिः तत्र अवयवाः सन्ति इति कल्पयति अतः तया कल्पनया अत्र आनन्दमयस्यापि इमे अवयवाः सन्ति इति बुद्धेः कल्पना वर्तते एतत् सर्वं न तु वस्तुतः आनन्दमयस्य अवयवाः सन्ति इति अत्र तात्पर्यमस्ति अतः आनन्दमयस्य अवयवानां निरूपणमस्ति श्रुत्या आनन्दमयस्य अवयवाः निरूप्यन्ते तथापि श्रुतेः तत्र तात्पर्यं नास्ति। प्रमाणमय अर्थात् पूर्वपक्षे उत्तरपक्षः तस्य अवयवाः सन्ति इति कथं जायते अत्र तु न लिखितमस्ति अत्र लिखितमस्ति किल उपनिषदि तत् पश्यतु का पृष्ठसङ्ख्या अस्ति 25 पश्यतु कुत्र आयाति सर्वत्र आयाति तस्येष एव शारीर आत्मा यः पूर्वस्य न इदं वाक्यं सर्वत्र आयाति पेज नंबर 25 आगच्छतु तत्र पश्यतु तस्य एष एव एष एव इत्युक्ते एषः इत्युक्ते यः तस्य इदानीं चिन्तयतु विज्ञानमयस्य तस्य नाम विज्ञानमयस्य एष एव एष इत्युक्ते यः पूर्वः कः मनोमय एष एव शारीरः आत्मा वर्तते यः पूर्वस्य अनन्तरं तस्माद् वा एतस्माद् विज्ञानमयात् अन्योन्यत्र आत्मा आनन्दमय तर्हि तस्येष एव शारीरः आत्मा यः पूर्वस्य इति सर्वत्र आयाति पश्यतु पेज 24 मध्ये अपि यतो वाचो निवर्तन्ते द्वितीयपङ्क्तौ तस्येष एव शारीर आत्मा यः पूर्वस्य एतद् वाक्यं सर्वत्र आयाति तत्र एवम् उच्यते। अनन्तरं तृतीयं सूत्रमस्ति तद्धेतु व्यपदेशात् तद्धेतु व्यपदेशात् च सर्वस्यापि विकारजातस्य सानन्दमयस्य कारणत्वेन ब्रह्म विपदिश्यते सर्वोऽपि यः विकारजातः वर्तते तस्य कारणरूपेण यः आनन्दमयः वर्तते स एव तत्र आनन्दमयः नाम आनन्दमयस्यापि कारणत्वेन ब्रह्मेव व्यपदिश्यते कथ्यते इदं सर्वम् असृजत यदिदं किञ्च इति न च कारणं सद्ब्रह्म स्वविकारस्य आनन्दमयस्य मुख्यया वृत्त्या अवयव उपपद्यते इदानीं कारणं सद् यद् ब्रह्म वर्तते
तद् ब्रह्म स्वविकारस्य इत्युक्ते आनन्दमयः ब्रह्मणः विकारः वर्तते। आनन्दमयः ब्रह्मणः विकारः वर्तते इत्युक्ते ब्रह्म तु मुख्यं कारणं वर्तते। अनन्तरम् आनन्दमयः तद् ब्रह्मणः विकारः वर्तते। अतः कारणं सद् यद् ब्रह्म वर्तते तद् ब्रह्म स्वविकारस्य नाम आनन्दमयस्य मुख्यया वृत्त्या अवयवः न उपपद्यते। ब्रह्म तु कारणमस्ति, तद् कारणभूतं ब्रह्म आनन्दमयस्य अवयवः कथं भवितुमर्हति? यथा अयं यः आत्मा वर्तते, चिन्तयतु, एतस्य आत्मनः शरीरम् अवयवः इति कल्पयितुं शक्यते, है न? किन्तु शरीरस्य अवयवः आत्मा इति कल्पयितुं न शक्यते। तद्वदेव स्वविकारस्य आनन्दमयस्य कारणं ब्रह्म वर्तते। अतः तदेव ब्रह्म स्वविकारस्य स्वकार्यस्य आनन्दमयस्य अवयवः इति रूपेण कल्पयितुं न शक्यते, न? एवं रूपेण न अपराणि अपि सूत्राणि इति सूत्रत्रयम् एवं व्याख्याय भाष्यकारः वदन्ति, अपराणि अपि सूत्राणि यथा संभवम् उच्चवाक्ये निर्दिष्टस्यैव ब्रह्मणः उपपादकानि द्रष्टव्यानि, एवं अस्माभिः द्रष्टव्यानि। गुरु जी, यहाँ पे जो सूत्रों का जो अर्थ बताया वो वृत्तिकार के मत में और भाष्यकार के मत में क्या अंतर है? अंतर है ना, अंतर यह है कि मुख्य अंतर तो यह है कि वृत्तिकार के मत में आनंदमय ब्रह्म है जी, और भाष्यकार के मत में आनंदमय ब्रह्म नहीं है। आनंदमय तो ब्रह्म का विकार है। तो आनंदमय कौन है? तो आनंदमय वस्तुतः जीव भी हो सकता है या बुद्धि भी हो सकती है, जीव या बुद्धि, ये दोनों। और इसका विचार यहाँ नहीं किया कि आनंदमय कौन है, ये भाष्यकार ने फिर यहाँ नहीं बताया। साक्षात आनंदमय ब्रह्म नहीं है, बस यही बताया, लेकिन कौन है ये तो नहीं बताया। तो ये आगे बताएंगे। हाँ, क्योंकि आगे एक पृथक अधिकरण है और वो अधिकरण आएगा, मुंडक उपनिषद का एक मंत्र आता है, द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वादुवत्ति अनश्नन् अन्यो विचाकशीति। है ना? इदानीमत्र द्वा सुपर्णा, ये दो कौन है, इनका विचार करेंगे। तो इनका विचार करने के लिए आगे साक्षात वहाँ एक अधिकरणी आएगा, ये दो कौन है ना? ये दो कौन है, ये साक्षात अधिकरण आएगा, तब वहाँ ये विचार करेंगे वो आनंदमय कौन है। हाँ, तो वहाँ विचार करेंगे कि आनंदमय कौन है। हाँ, और आप पेज 180 में आइए, वो कठोपनिषद का मंत्र है और इसका भी एक अधिकरण आएगा। वो दो कौन है, उन दोनों का ही कठोपनिषद में भी कथन आया है। देखिए 180, ऋतम पिबंतो, पिबंतो द्विवचन से प्रयोग वर्तते, है ना? ऋतम पिबंतो सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे छाया तपौ ब्रह्मविदो वदन्ति पंचाग्नियो ये च तृणाचिकेताः, है ना? ऋतं पिबन्तो कौ द्वौ इति तत्र अग्रे विचारः क्रियते। तब वहाँ कहेंगे कि जो ऋत यानी कर्मफल का भोग करने वाला, है ना? तो वो एक उसमें से आनंदमय है। वो आनंदमय कौन है, तो यहाँ बताएंगे, वह जीव अथवा बुद्धि, ऐसा विषय आएगा। अतएव भाष्यकारेण अत्र आनंदमयः कः इति स्पष्टं नोक्तं, यतोहि अग्रे तद्वक्ष्यते एवं। तो इदानीम् अग्रिमम् अधिकरणं वयं पठामः। एतस्य अधिकरणस्यापि विषयवाक्यं यदस्ति तदेकवारं पश्यामः, है ना? विषयवाक्यं छान्दोग्योपनिषदः विषयवाक्यमस्ति, है ना? अतः तत्र कथमस्ति तदेकवारं वयम् अत्रैव मूले पश्यामः। छान्दोग्योपनिषदि एषः मन्त्रः वर्तते, प्रथम अध्यायस्य 7मः खण्डः वर्तते, 6ठः मन्त्रः वर्तते। कथमस्ति? अथ यदेवेतद् आदित्यस्य शुक्लं भाः सैव सा अथ यन्नीलं परः कृष्णं, है ना? परः कृष्णं तद् अमः
है ना। तत्साम, अमः ऋचा का नाम होता है। तद अमः तत्साम अथ य एषो इतः आरभ्य अथ य एषो अंतरादित्ये हिरण्मयः पुरुषो दृश्यते हिरण्यसमश्रुः हिरण्यकेश आपृणखात् सर्व एव सुवर्णः तस्य यथा कप्यासं पुण्डरीकमेवाक्षिणी तस्य उत इति नाम स एष सर्वेभ्यः पाप्मभ्यः उदितः उदेति हवै सर्वेभ्यः पाप्मभ्यो य एवं वेद तस्य ऋक् च साम च गेष्णौ तस्मात् उद्गीतः तस्मात्त्वेवोद्गायेत उद्गाते तस्य हि गाता स एष ये च अमुस्मात् परांचो लोकात् तेषां चेष्टे देवकामानां चेत्यधिदैवतम्। तो यहाँ एक ऐसे पुरुष का वर्णन किया जा रहा है कि यह हिरण्मयः पुरुषः दृश्यते। कुत्र दृश्यते? यह एषः अंतरादित्ये। अंतरादित्ये इत्युक्ते आदित्यमण्डलं, सूर्यमण्डलम्, आदित्यमण्डलं यद् वर्तते तस्य अन्तः कश्चित् हिरण्मयः पुरुषः दृश्यते। वस्तुतः ये प्रसंग जो छांदोग्य उपनिषद के प्रथम अध्याय का वह उपासना का प्रसंग है। तो कश्चित् उपासकः उपासनां करोति, जब वह उपासना कर रहा है तब उसको इस सूर्य मंडल के अंदर एक ऐसा पुरुष दिखाई दे रहा है। और वह पुरुष कैसा है? तो कहा अंतरादित्ये हिरण्मयः, स हिरण्मयः पुरुषः वर्तते, सुवर्णमयः, हिरण्यं नाम सुवर्णं, सुवर्णमय पुरुषः दृश्यते। हिरण्य समश्रुः, तस्य समश्रु अपि हिरण्य न सुवर्णमयं वर्तते। हिरण्यकेशः, केश भी उसके सोने जैसे चमकीले हैं। अनंतरम आपरणखात सर्व एव सुवर्णः, आपरणखात है ना, एकदम पैर के नाखून से लेकर सिर तक पूरा एकदम ऐसा सोने जैसा है, वह प्रकाशित हो रहा है। और उसके नेत्र कैसे हैं? तो कहा तस्य यथा कप्यासम, कप्यासम पुंडरीकम, है ना, कमल, कमल भी अलग अलग प्रकार के होते, उसमें से जो क्या कहेंगे, पिंक, पिंक एक तो एकदम रेड कमल होता है ना, और एक गुलाबी जैसे। तो यथा कप्यासम पुंडरीकम यथा कमलम भवति तथैव तस्य अक्षिणी, दोनों आंखें उसकी। और उस पुरुष का नाम क्या है जो उस हिरण्य मंडल में दिखाई दे रहा है? तस्य उत इति नाम, तस्य नाम वर्तते उत इति नाम। और वह कैसा है? उसके गुणों का वर्णन किया गया है। स एषः यह पुरुषः वर्तते, सः सर्वेभ्यः पापमभ्यः, सारे पापों से उदितः, मुक्तः, सारे पापों से मुक्त है वह, यानी पाप है उसको कभी लगते ही नहीं, सारे पापों से वह मुक्त है, पाप पुण्य से। और फिर कहा उदेति हवै सर्वेभ्यः पापमभ्यः यह एवं वेद, और यह कश्चित् उपासकः तम एवं वेद, उस पुरुष को इस प्रकार से उसके यथार्थ रूप से जान लेता है, वह भी सारे पापों से उदेति, मुक्त हो जाता है। ठीक है। और फिर कहा कि तस्य ऋच साम च गेष्णो, अब वो जो पुरुष दिखाई दे रहा है तो उस पुरुष के गेष्णो, गेष्णो यानी जो संधि स्थान होते हैं हमारे जॉइंट्स, तो उसके भाई जो दिखाई दे रहा है तो उसके शरीर के जो स्थान है उसमें जॉइंट्स क्या है? तो कहा ऋक और साम है उसके गेष्णो, ऋच साम च गेष्णो तस्मात् उद्गीतः, तस्मात् सह उद्गीतः वर्तते। और ये जो प्रकरण है ये चांदोग्य उपनिषद में जो उद्गीत विद्या है उस उद्गीत विद्या का प्रकरण है। अतः तस्मात् उद्गीतः सह उद्गीतः वर्तते, है ना। तस्मात्त्वेव उद्गाता एतस् उद्गाता एतस्य ही गाता, इसलिए जो भी वस्तुतः उद्गाता है वो सामगान, जो उद्गाता सामगायकः, यह उद्गाता भवति सः यद उद्गायति वस्तुतः एतस्य एव पुरुषस्य उद्गाता वर्तते। जो सामवेद है उद्गाता है वह जिसका कथन करता है वस्तुतः इसी का ही कथन कर रहा है वो उद्गाता, है ना। स एष ये, और वह एषः पुरुषः कीदृशः वर्तते कि स एष ये च अमुस्मात् परांचो लोकः, कि अमुस्मात् इत्युक्ते अमुस्मात् सूर्यमण्डलात् परांचो ये लोकाः सन्ति, है ना, नाम उपरि ये लोकाः सन्ति, तेषां चेष्टे, उनका वह अधिपति है।
उन लोगों का भी ये अधिपति है। देव कामानाम चैत्य देवतम, है ना। देव कामानाम की ऐसे जो लोग जहाँ कामना होती है, ऐसे कामना की पूर्ति करने वाले ऐसे जो ऊर्ध्व लोक हैं, उन ऊर्ध्व लोकों का भी वह अधिपति है। ये उस पुरुष का कौन सा रूप बताया है? अधिदैवतम रूपम बताया है। उस आदित्य मंडल में दिखाई देने वाले पुरुष का अधिदैवत रूप है। ऐसे ही ऐसे उसके आध्यात्मिक रूप का भी वर्णन यहाँ किया गया है ना। अथ अध्यात्मं सप्तमे खंडे तस्य अध्यात्म रूपस्य वर्णनं कृतं वर्तते। तर्हि इदानीम् एतत् सर्वम् आदाय अत्र यद् एषः पुरुषः कः वर्तते, हिरण्मय पुरुषः कः वर्तते, तस्य विचारः अत्र एतस्मिन् अधिकरणे क्रियते, अग्रिमे अधिकरणे। अतः अधिकरणस्य नाम अस्ति अन्तराधिकरणम्। किं नाम? अन्तराधिकरणम्। अन्तराधिकरणं तदेव अस्ति किल? अन्तरधिकरणम्। अन्त अस्तु तर्हि अन्तः अधिकरणम्, अन्तरा अथवा अन्तः अधिकरणम्, अन्तरधिकरणं तद्भवितुमर्हति। अतः अन्तः इत्युक्ते आदित्यमण्डलस्य अन्तः यः पुरुषः दृश्यते सः कः इति विचारात्मकमिदम् अधिकरणम् अस्ति। अतः भाष्यकारः इदानीं वदन्ति इदम् आम्नायते, आम्नायते इत्युक्ते श्रुतौ श्रूयते। किम्? अथ यः एषः अन्तरादित्ये हिरण्मयः पुरुषो दृश्यते, हिरण्यसमश्रुः हिरण्यकेशः आपरणखात् सर्व एव सुवर्णः इति वाक्यम् अस्माभिः पठितं, है ना। अनन्तरं तस्य यथा कप्यासं पुण्डरीकमेव अक्षिणी तस्य उत् इति नाम स एष सर्वेभ्यः पाप्मभ्यः उदितः। अनन्तरम् उदेति हवै सर्वेभ्यः पाप्मभ्यः यः एवं वेद इत्यधिदैवतम् इति अधिदैवतं रूपम् उक्तं। ततः परं तस्य अध्यात्मरूपस्यापि वर्णनमस्ति। अथ य एषो अन्तरक्षिणी पुरुषो दृश्यते इत्युक्ते आदित्यमण्डले यः पुरुषः दृश्यते, हिरण्मय पुरुषः दृश्यते, तद्रूपं तस्य अध्यात्मरूपं वर्तते। अनन्तरं सः एव पुरुषः एतस्मिन् अक्षिणी अपि दृश्यते, है ना। यदा कश्चित् अस्माकं नेत्रे पश्यति तदानीमपि तत्र पुरुषस्य आकृतिः दृश्यते, है ना। अहं यथा भवत्याः नेत्रे पश्यामि तर्हि काचित् आकृतिः दृश्यते। तर्हि आदित्यमण्डले यः पुरुषः वर्तते स एव पुरुषः एषः वर्तते। अनन्तरम् अक्षिणी यः पुरुषः दृश्यते तद् एतस्य पुरुषस्य अध्यात्मरूपम् अस्ति। तत्तु अधिदैवतं रूपम् अस्ति, एतद् अध्यात्मरूपम् अस्ति। अतः उच्यते अथ यः एषः, एषः नाम एषः हिरण्मयपुरुषः अन्तरक्षिणी, अन्तः अक्षिणी, है ना। अक्षिणी अन्तः दृश्यते, पुरुषः दृश्यते, तत् तस्य अध्यात्मरूपम् अस्ति। एवं रूपेण तस्य वर्णनम् अग्रे अस्ति, तस्य गुणानां वर्णनमपि अस्ति इत्यादि। तत्र मंत्र समूहः वर्तते, है न। पश्यतु कथम्। अथ अध्यात्मं वागेव ऋक्, है न, प्राणः साम, है न। इदानीं शरीरमस्ति, वाक् वर्तते, सा वाक् एव ऋक् वर्तते, प्राणः साम वर्तते। एतस्यां ऋचि अध्यूढं साम, तस्माद् ऋच्यध्यूढं साम गीयते। वागेव सा प्राणो, प्राणः अमः तत्साम, चक्षुरेव ऋक् आत्मा साम, एतस्यां ऋचि अध्यूढं साम, तस्माद् ऋचि अध्यूढं साम गीयते, है न। चक्षुरेव सा आत्मा, अमः तत्साम, श्रोत्रमेव ऋक् मनः ऋक्, अनन्तरं संधि अस्ति, ऋक् मनः साम, एतस्यां ऋच्यध्यूढं साम, तस्माद् ऋच्यध्यूढं साम गीयते। श्रोत्रमेव सा मनः अमः तत्साम। अथ यदेतद् अक्षणः शुक्लं भाः सैव ऋक्, अथ यन्नीलं परः कृष्णं तत्साम। एवं रूपेण तस्य सर्वस्य तस्य अध्यात्मस्वरूपस्य अत्र वर्णनमस्ति। साम इति कथम् उच्यते? इदानीं साम इत्युक्ते साक्षात् सामवेदः इति न, है न। साम इत्युक्ते ऋक् भवति किल, मन ऋक्,
तस्याः प्रकाराः भवन्ति किल, ऋक् इत्युक्ते मन्त्रः, तस्य बहवः प्रकाराः भवन्ति किल। अतः कुत्रचित् साम अमः एवं रूपेण बहवः भेदाः सन्ति। यथा पञ्चधा सामविकाराः उच्यन्ते, सामविकाराः पञ्चधा अथवा भक्ति इति उच्यते। भक्ति इत्युक्ते इदानीं भजनं न, सामभक्तयः, सामभक्तिः, भक्तीनां तत्र प्रकाराः, साम्नः अपि प्रकाराः सन्ति तत्र। तद् वस्तुतः ये सामवेदस्य ये अध्ययनं कुर्वन्ति तद् ते एव वस्तुतः सम्यक् अवगन्तुं पारयन्ति। तत्र किं भवति इदानीं पश्यतु, सामवेदस्य श्रवणं यदि कृतं तर्हि भिन्नेन भिन्नेन स्वरेण मन्त्राणाम् उच्चारणं भवति। स्वरभेदेन सा ऋक् विद्यते, स्वरभेदेन सा ऋक् भिद्यते, मन्त्रः भिन्नः भिन्नः भवति, तस्य उच्चारणं क्रियते। अनन्तरं तद् आङ्ग्लभाषायाम् एवं वक्तुं शक्यते, ट्यून् भवति किल, तस्य अर्थः कोऽपि न भवति। किमपि गीतं गायति मध्ये ठन् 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 एवं किमपि एवं वदति किल, ट्यून् ट्यून् यद् भवति। एवमेव सामस्य साम्नः अपि एतादृशाः प्रकाराः भवन्ति, बहवः प्रकाराः भवन्ति। महान् विस्तारः वर्तते तत्र। आङ्ग्लभाषायां तत् ट्यून् इति अस्माभिः उच्यते। इदानीं यदि कोऽपि वदति अस्तु गीतं गायति, इदानीम् एतस्य कः अर्थः, अर्थं पृच्छतु, अर्थं वदति वा कोऽपि अर्थं, किन्तु तथापि भवति किल, गीते भवति वा न भवति, भवति। तद्वदेव यदा मन्त्राणाम् उच्चारणं भवति, नाम सस्वरम् उच्चारणं भवति, मध्ये एवं साम् अपि भवति, दीति भवति, बहवः प्रकाराः तत्र भवन्ति। एवं यथेष्टं प्रकारस्य उच्चारणं तत्र कर्तुं न शक्यते, निर्दिष्टाः भवन्ति। सः विषयः अत्यन्तं विस्तृतः भवति, मयापि तथा अधिकं न ज्ञायते, किन्तु तथा एवं ट्यून् विशेषः इति साम् इति वक्तुं शक्यते। किञ्चिदपि त्रुटिः भवेत् तर्हि किं स्वरतो वर्णतो तत्तु अस्ति, स वाग्वज्रो भूत्वा यजमानहीनस्ति, तत्तु अस्ति एव, काचिदपि त्रुटिः भवति तदानीं तु। अतः तत्र अत्यन्तम्, अतः एव सामगायकाः अत्यन्तं दुर्लभाः सन्ति इदानीं, सामवेदिनः अत्यन्तं दुर्लभाः सन्ति, अत्यन्तं कष्टसाध्यं तत् कार्यमस्ति, अत्यन्तं परिश्रमसाध्यं कष्टसाध्यमस्ति। अतः साम साम इति रूपम् आयाति न। इदानीम् अत्र संशयः कः? इदानीं संशयः एवं वर्तते, किं विद्याकर्मातिशयवशात् प्राप्तोत्कर्षः कश्चित् संसारी सूर्यमण्डले चक्षुषी च उपास्यत्वेन श्रूयते, किं वा नित्यसिद्धः परमेश्वर इति संशयः वर्तते कि एषः हिरण्मयपुरुषः कः वर्तते, आदित्यमण्डले दृश्यमानः एषः पुरुषः कः, न किं कश्चित् संसारीणां जीवः सः अस्ति, अथवा जीवः अपि कीदृशः, सर्वोऽपि जीवः तु सः तु अत्रैव भवति, सूर्यमण्डले कथं गन्तुमर्हति। तदात्र उच्यते विद्याकर्मातिशयवशात् प्राप्तोत्कर्षः, कश्चित् प्राप्तः उत्कर्षः येन सह प्राप्तोत्कर्षः, है न। उत्कर्षप्राप्तिः कथं, तर्हि विद्याकर्मातिशयवशात्, है न, विद्यायाः अतिशय, ज्ञानस्य अतिशय, अनन्तरं कर्मणामपि अतिशय, तर्हि कर्मणामपि अतिशय विद्यया देवलोकः इति श्रुतिः वदति किल, विद्यया देवलोकस्य प्राप्तिः भवति, कर्मणा पितृलोकः। तर्हि तद्वदेव केनचित् कर्मणा कयाचित् विद्यया कदाचित् सः सूर्यमण्डले प्रविष्टवान्, कश्चित् जीवः, कश्चित् योगी, एतादृशः सः जीवः कश्चित् एतादृशः संसारी अत्र हिरण्मयपुरुषत्वेन उपास्यत्वेन तत्र निर्दिष्टः अस्ति, अथवा नित्यसिद्धः परमेश्वरः, यतोहि उपासनायाः प्रकरणमस्ति। अनन्तरम् अन्ते मन्त्रेण अपि उच्यते एतादृशः यः पुरुषः वर्तते सः पुरुषः उपास्यः वर्तते, इत्युक्ते अत्र उपासना वर्तते, सः पुरुषः उपास्यः वर्तते। तर्हि एषः उपास्यः कः वर्तते, यः हिरण्मयपुरुषः, हिरण्यसमश्रु आपरणखात् सर्वः एव सुवर्णः, एतादृशः यः पुरुषः वर्तते, अनन्तरम् अक्षिणी अन्तः अपि यः पुरुषः, सः एव पुरुषः दृश्यते, सः कः, सः कश्चित् जीवः अस्ति अथवा नित्यसिद्धः परमेश्वरः, इत्युक्ते उपास्यः कः। तदानीं पूर्वपक्षी किं वदति, किं तावत् प्राप्तं, सः वदति संसारी इति,
अत्र उपास्यत्वेन यस्य श्रवणमस्ति सः कश्चित् संसारी जीवः एव अस्ति। कुतः किं कारणं? तदा पूर्वपक्षी वदति न रूपवत्वश्रवणात्, अत्र रूपस्य श्रवणमस्ति किल। हिरण्यसमश्रुः, हिरण्यकेशः, आपरणखात् सर्व एव सुवर्णः, रूपस्य श्रवणमस्ति है न। कि आदित्यपुरुषे तावत् हिरण्यसमश्रुः इत्यादि रूपम् उदाहृतमस्ति है न। अनन्तरं अक्षिपुरुषस्यापि रूपं, तत्रैव रूपस्य अतिदेशः वर्तते कि अक्षिपुरुषे अपि तदेव अतिदेशेन प्राप्यते है न। कि तस्य एतस्य तदेव रूपं यद् अमुष्य रूपं, यद् अमुष्य रूपं नाम एतस्य अक्षिपुरुषस्यापि तदेव रूपम् अस्ति यद् रूपम् अमुष्य पुरुषस्य, अमुष्य नाम तस्य आदित्यमण्डलस्य पुरुषस्य वर्तते है न। पूर्वपक्षी वदति न च परमेश्वरस्य रूपवत्वं युक्तं, परमेश्वरः रूपसहितः इति तु युक्तं नास्ति, परमेश्वरस्य रूपवत्वं युक्तं नास्ति। स्वयं श्रुतिः वदति अशब्दम् अस्पर्शम् अरूपं, स्वयं श्रुतिः वदति ब्रह्म कीदृशं वर्तते, अरूपं है न, अरूपम् अव्ययम् एवम् इति श्रुतेः। अपि च आधारश्रवणाच्च अनन्तरम् एषः यः पुरुषः वर्तते तस्य पुरुषस्य आधाररूपेण अपि किञ्चित् श्रूयते है न। यः एषः अन्तरादित्ये, अन्तरादित्ये सप्तम्यन्तं पदमस्ति, आधारवाच्यकं पदम् अन्तरादित्ये। आदित्यस्य अन्तः इत्युक्ते आदित्यः तस्य पुरुषस्य आधारः वर्तते, सः पुरुषः आधेयः वर्तते। अनन्तरं स एव पुरुषः अक्षिणी अपि दृश्यते, तर्हि अक्षि तस्य आधारः वर्तते। अतः यः एषः अन्तरक्षिणी इति। परमेश्वरस्तु आधाररहितः वर्तते, स तु सर्वाधारः वर्तते। तर्हि परमेश्वरस्य अन्यः कः आधारः भवितुमर्हति? न भवितुमर्हति। न च नहि अनाधारस्य स्वमहिम प्रतिष्ठस्य सर्वव्यापिनः परमेश्वरस्य आधारः उपदिश्येत। परमेश्वर तो सर्वाधारः वर्तते है न। यथा चान्दोग्यस्य सप्तमाध्याये नारदः यदा सनत्कुमारं पृच्छति कि स इत्युक्ते सः य भूमा परमात्मा भगव, हे भगवन् कस्मिन् प्रतिष्ठित, तस्य परमात्मनः आधारः कः, का प्रतिष्ठा वर्तते? तदा नारदः किं वदति? स्वे महिम्नि। परमात्मा तु स्वे महिम्नि एव प्रतिष्ठितः वर्तते, तस्य न कोऽपि आधारः वर्तते। पुनः महिमा इत्युक्ते महिमा तदस्ति किल, एतावानस्य महिमा ततो ज्ञायांश्च पुरुषः तदेव इति। अनन्तरं परमात्मा कीदृशः वर्तते? आकाशवत् सर्वगतश्च नित्यः, आकाशवत् सर्वगतः अस्ति, नित्यः अस्ति। तर्हि आकाशस्य यथा कोऽपि आधारः एव नास्ति, सर्वगतः यः भवति तस्य आधारः भिन्नः न भवितुमर्हति इति च श्रुती भवतः इति। अनन्तरम् ऐश्वर्यमर्यादाश्रुतेश्च तृतीयं कारणमस्ति कि एषः यः अक्षिपुरुषः वर्तते तस्य यद् ऐश्वर्यमस्ति तस्य मर्यादा श्रूयते। मर्यादा नाम परिचिन्नत्वं श्रूयते, अवधिः श्रूयते कि तस्य एतावदेव ऐश्वर्यमस्ति। कथं? स एष ये च अमुस्मात् पराञ्चो लोकाः तेषां चेष्टे देवकामानाम् इत्यादि इति आदित्यपुरुषस्य ऐश्वर्यमर्यादा। स एष ये च एतस्मात् अर्वाञ्चो लोकाः तेषां चेष्टे मनुष्यकामानाम् इति अक्षिपुरुषस्य मर्यादा तत्र श्रूयते। न च परमेश्वरस्य मर्यादावद् ऐश्वर्यं युक्तं, परमेश्वरस्य यद् ऐश्वर्यमस्ति तद् मर्यादावत् इति न युक्तं। मर्यादावद् इत्युक्ते सीमितं, परमेश्वरस्य एतावदेव ऐश्वर्यमस्ति इति एवं नाम सीमाङ्कनं वा परिचिन्नत्वं कर्तुं न शक्यते। परमेश्वरस्य तु ऐश्वर्यं निरतिशयं वर्तते। तदेव श्रुतिः वदति स एषः सर्वेश्वरः, परमात्मा सर्वेश्वरः, एष भूताधिपतिः, एष भूतपालः, एष सेतुः, विधरण एषां लोकानाम् असंभेदाय इति अविशेषश्रुतेः। परमेश्वरस्य ऐश्वर्यं श्रुतिः अविशेषतया प्रतिपादयति, विशेषण अविशेषतया अपरिचिन्नतया प्रतिपादयति। तस्मात् पूर्वपक्षी वदति तस्मात् न अक्ष्यादित्ययोः न अक्षिणी आदित्ये च अक्ष्यादित्ययोः अन्तः न परमेश्वरः न। यः उपास्यत्वेन पुरुषः अत्र उक्तः अस्ति सः पुरुषः परमेश्वरः नास्ति इति इत्येवं प्राप्ते ब्रूमः। तदानीम् इदानीं सिद्धान्तसूत्रमस्ति अन्तस्तद्धर्मोपदेशात्।
अतः एतत् सिद्धान्तसूत्रमस्ति। अन्तः नाम आदित्यस्य अन्तः अक्षिणी अन्तः यः पुरुषः उपास्यत्वेन श्रूयते सः अन्तः यः पुरुषः अस्ति सः परमेश्वरः अस्ति। कुतः? तद्धर्मोपदेशात्। यतोहि एतस्य पुरुषस्य ये धर्मः अत्र उक्ताः सन्ति ते धर्मः जीवस्य न भवितुमर्हन्ति, ते धर्मः परमेश्वर एव सम्भवन्ति इति सूत्रस्य अर्थः। तद्वयम् अग्रिमे कक्षायां श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ